न रूपमस्येह ततोपलभ्यते नन्तो न चातिर्नटि सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गत्वा न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी निर्माणमोहाजितसङ्गदोष अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वै विमुक्ता सुखदुःखसंज्ञै गच्छन्ति अमूढा पदमव्ययं तत् न तद्भाषयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्नाम परमं मम ममैवांश जीवलोके जीवभूतः सनातना मनः शस्त्राणीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यत् वाप्नोति यच्चापि उत्क्रमातीश्वर गृहीत्वैतानि सव्याति वायुर्गन्धानि वाशयत् श्रोत्रं चक्षुस्पर्शनं च रसनं गृहाणमेव च अधिश्चायं मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानान् वा गुणान्वितं विमूढनानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्ति आत्मनि अवस्थितं यतन्तो अपि यत्कृतात्मानो नैनं पश्यन्ति अचेतसा यत् आदित्यगतं तेजो जगत् भाषयते अखिलं यच्चन्द्रमासि यच्चग्नौ तत्तेजो विधिमामकं गामाविश्य च भूतानि धारयाम्यहमोजसा पौष्णामि च सदि सर्वा सोमो भूत्वा रसात्मका अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रिता प्राणापानसमायुक्ता पचामि अन्नं चतुर्विधं सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतज्ञानम् अपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेद विद्येव चाहं द्वाविमौ पुरुषौ लोके शरशाक्षरेव च सरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेति उदारिता यो लोकत्रयमाविश्य बिभर्ति अव्ययीश्वर यस्माच्चरमतीतोऽहं यच्चरादपि चोत्तमः अतोऽस्ति लोके वेदे च प्रतीतः पुरुषोत्तमः यो मामेवं सम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रमिदं युक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् कृतकृतयश्च भारत ओं तत्सत् इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगनाम 15 अध्यायः।